एकस्मिन् विशाले ग्रामे कश्चन भिक्षुकः आसीत्। यद्यपि सः उन्नतः दृढकायः च युवकः आसीत्, तथापि सः भिक्षाटनं करोति स्म। मार्गे यः कोऽपि मिलति तं सः कथयति, कृपया भिक्षां यच्छतु, दरिद्राय दानं करोतु, पुण्यं प्राप्नोतु इति। केचन जनाः तस्मै धनं यच्छन्ति, केचन च तर्जयन्ति। एकदा तेन मार्गेण कश्चित् धनिकः आगच्छति। सः भिक्षुकः मनसि एवं चिन्तयति, अहो मम भाग्यम्, अद्य अहं प्रभूतं धनं प्राप्नोमि इति। भिक्षुकः धनिकं वदति, आर्य, अहम् अतीव दरिद्रः अस्मि, कृपया दानं करोतु इति। धनिकः तं पृष्टवान्, त्वं किम् इच्छसि? आर्य, अहं प्रभूतं धनमिच्छामि इति सहसा विनयम् उक्तवान्। तदा धनिकः वदति, अहं तुभ्यं 1000 रूप्यकाणि इच्छामि, त्वं मह्यं तव पादौ यच्छ। भिक्षुकः वदति, अहं मम पादौ तुभ्यं कथं ददामि? विना पादौ कथं वा चलामि? धनिकः वदति, अस्तु, त्वं 5,000 रूप्यकाणि स्वीकुरु, मह्यं तव हस्तौ यच्छ। भिक्षुकः वदति, हस्ताभ्यां विना अहं कथं भिक्षां स्वीकरोमि? एवमेव धनिकः सहस्राधिकैः रूप्यकैः तस्य अनेकानि शरीराङ्गानि क्रेतुम् इष्टवान्, किन्तु भिक्षुकः निराकृतवान्। तदा धनिकः उक्तवान्, पश्य मित्र, तव समीपे एव सहस्राधिकमूल्यकानि वस्तूनि सन्ति, तथापि किमर्थं त्वम् आत्मानं दुर्बलं मन्यसे? सौभाग्येन एव वयं मानवजन्म प्राप्तवन्तः। अस्य सफलतार्थं प्रयत्नं कुरु, इतः गच्छ, शुभं भवतु इति। तस्मात् दिनात् भिक्षुकः भिक्षाटनं त्यक्त्वा परिश्रमेण धनार्जनं कृत्वा सगौरवं जीवनयापनम् आरब्धवान्।